ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तदेकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासाश्रयविधिप्रकरणे भवामः। अस्य प्रकरणस्य अस्माकं क्रमे 20 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः तत्र नक्षत्राद्वा इति सूत्रं पठितं। तच्च गणसूत्रमपि भवति, अपि च अष्टाध्यायीसूत्रम् अपि भवति, परन्तु उभयत्र पाठे तु प्रयोजनं नास्ति इति अस्माभिः विस्तरेण गतेषु पाठेषु चर्चितमेव। क्वचित् एकत्रैव पाठः मन्यते इत्यपि अस्माभिः विचारितम् अस्ति काशिकादीन् ग्रन्थान् दृष्ट्वा। तत्र रोहिणीषेणः रोहिणीसेनः इति विकल्पेन रूपद्वयं साधितं। शतभिषक्सेनः इति तु अस्माभिः तस्य प्रत्युदाहरणं दृष्टम्। एवञ्च सुषामादिगणः आकृतिगणः भवति इत्यपि अस्माभिः दृष्टम्। ततश्च पुनः तत्र षष्ठाध्यायस्य तृतीयपादं प्रति प्रविश्य अन्यशब्दस्य दुगागमव्यवस्थाम् उक्तवान् ग्रन्थकारः। केषुचित् आशीरादिषु शब्देषु परतः तत्सम्बद्धं सूत्रं तेन पठितम्। अषष्ठ्यतृतीयास्थस्यान्यस्य दुगाशीराशास्था सुगोतिकारकरागच्छेषु इति। तस्य अस्माभिः क्रमशः अन्यदाशीः, अन्यदाशा, अन्यदास्था, अन्यदास्थितः, अन्यदुत्सुकः, अन्यदूतिः, अन्यत्कारकः, अन्यद्रागः, अन्यदीयः इति इमानि उदाहरणानि साधितानि। सर्वत्रापि अन्य इति शब्दस्य दुगागमः कृतः। ततश्च वार्तिकम् अत्र पठितं कारके छेचनायन्निषेधः इति। अतः तस्य नाम कारके परतः छ प्रत्यये परतः नाम सूत्रे कारकपरकत्वं यत् परिगणितं छ प्रत्ययपरकत्वं च यत् परिगणितं तत्परकत्वे सति तु अयं निषेधो न भवति। नाम तत्र तु षष्ठ्यस्थस्यापि अथवा तृतीयास्थस्यापि अन्यशब्दस्य दुगागमः भवत्येव। अतः अन्यस्य कारकः अन्यत्कारकः अन्यस्य अयम् अन्यदीयः इत्यपि तत्र तत्र प्रयोगः भवति, नाम दुगागमः भवत्येव इति। ततः परमस्माभिः अर्थे विभाषा इति सूत्रं पठितं। नाम अर्थे परतः अन्यशब्दस्य विकल्पेन दुगागमः इति तस्य अर्थः ज्ञातः। अन्यदर्थः अन्यार्थः इति रूपद्वयं तत्र साधितं। ततः परम् अस्माभिः कदादेशविधायकं सूत्रं कोः कत्तत्पुरुषेचि इति पठितम्। अजादावुत्तरपदे कु इत्यस्य स्थाने कदादेशः भवति, परन्तु तत्पुरुषे समासे। अतः कुत्सितः अश्वः कदश्वः इति रूपं साधितं। कुत्सितम् अन्नं कदन्नम् इति साधितं। तत्पुरुषे एव इदं भवति, अतः कूष्ट्रः राजा इत्यादि बहुव्रीहिस्थले तु न भवति इति। ततः परं वार्तिकमेकं पठितम् अस्माभिः त्रौच इति। नाम त्रिशब्दे परतः अपि तत्र कु इत्यस्य शब्दस्य स्थाने कदादेशः भवति, अतः कुत्सिताः त्रयः इति तत्र कत्त्रयः इति उदाहरणम् अस्माभिः दृष्टम् इति। एतावान् विषयः गतपाठे अस्माभिः पठितः। अद्य तावत् वयम् अग्रे पठामः। एवञ्च प्रकरणस्यास्य 21 पाठस्य च आरम्भः भवति। आम्, अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। अग्रिमं सूत्रम् अत्र भवति रथवदयोश्च इति। तत्र
रथपदयोः इति सप्तमीविभक्तेः द्विवचनं भवति। च इति अव्ययपदं भवति। तत्र रथश्च वदश्च रथवदौ तयोः रथपदयोः एवं तत्र विग्रहः ज्ञातव्यः भवति। कोः कत्तत्पुरुषेचि इत्यस्मात् सूत्रात् कोः कत् इति अनुवर्तते, तत्पुरुषे इत्यपि अनुवर्तते। उत्तरपदे इत्यस्य अधिकारस्तु वर्तते एव। समीचीनं। व्याख्याता किं कथयति पश्यामः। कोः तत्पुरुषे इति शेषः नाम तदेव नाम तत्र तद् योजयित्वा सूत्रार्थः तत्र पूरणीयः इत्यर्थः। तर्हि सूत्रार्थः कः भवति इति चेत् रथशब्दे परतः वदशब्दे परतः च तत्र कु इत्यस्य स्थाने कत् इति आदेशः भवति इत्यर्थः। तर्हि तत्र प्रथमम् उदाहरणं कद्रथः इति। तर्हि कुत्सितः रथः कद्रथः इति। रथस्य च कुत्सितत्वं बहुभिः प्रकारैः भवितुम् अर्हति। तस्य चक्रेषु समानता नास्ति अथवा सम्यक्तया न चलति, अश्वानाम् अधिकं बलं प्रयुङ्क्ते, अधिकः भारः तत्र अस्ति इत्यादयः अर्थाः। नाम कथञ्चिदपि तस्य कुत्सितत्वं भवितुम् अर्हति प्रसङ्गानुरोधेन। अस्तु, तर्हि नाम कुत्सितः रथः इति लौकिकविग्रहः, कु रथ सु इति अलौकिकविग्रहः। कुगतिप्रादयः इत्यनेन सूत्रेण तत्पुरुषसमासः प्रातिपदिकसंज्ञा सुबुलुक् कु रथ इत्यवस्थायां रथशब्दे परतः रथपदयोश्च इत्यनेन सूत्रेण कुस्थाने कदादेशः कत् रथ इत्यवस्थायां झलाञ्जषोन्ते इत्यनेन कत् इत्यस्य तकारस्य स्थाने दकारादेशः अतः कद् रथः कद्रथः इति प्रयोगः तत्र सिद्ध्यति। समीचीनम्। एवमेव अपरः प्रयोगः कद्वदः इति उक्तं। वदः नाम कः इति चेत् वदतीति वदः। व्याख्यात्रा किमपि उच्यते वा द्रक्ष्यामः। कुगतिसमासः आम्, ततः अग्रे कथयति वदतीति वदः, कुत्सितः वदः कद्वदः इति। अत्रापि पूर्ववदेव कुगतिप्रादयः इति समासः प्रातिपदिकसंज्ञा सुबुलुक् कु वद इति यदा लभ्यते तदा रथवदयोश्च इत्यनेन सूत्रेण कुस्थाने कदादेशे सति कत् वद पुनः जष्ट्वेन तकारस्य दकारः कद् वद कद्वदः इति। अतः यथा रावणः कद्वदः आसीत्, दुःशासनः कद्वदः आसीत्, दुर्योधनः कद्वदः आसीत्, शुक्निः कद्वदः आसीत्, नास्माभिः कद्वदैः भाव्यम्। एवं रीत्या तत्र अस्माभिः प्रयोगाः कर्तुं शक्यन्ते। विशिष्टाः इमे प्रयोगाः सन्ति। कद्रथे नारोहणीयम्, अन्यथा क्वचित् दुर्घटना स्यात्। यथा अद्यत्वे तु आधुनिकाः रथाः वर्तन्ते, बसयानं कारयानम् इत्यादयः। अतः परन्तु तेषां रथः इति व्यवहारः न, रथस्तु तत्र तदेव यत्र अश्वैः कर्षणं क्रियते स्म पूर्वं तादृश तत्र चक्रचतुष्टयेन युक्तः अथवा चक्रद्वयेन युक्तः कश्चन गमनागमनाय अथवा युद्धादिषु प्रयुज्यमानः कश्चन शकटविशेषः रथशब्दवाच्यः भवति। अतः तत्रापि यथा प्रसङ्गम् अस्माभिः प्रयोगाः कर्तुं शक्यन्ते। भवतु। अग्रिमं सूत्रं पश्यामः। रथवदयोश्च इति सूत्रे तु एतावानेव विशेषः। अग्रिमं सूत्रं भवति तत्र त्रिणे च जातौ इति सूत्रस्य पदपरिचयं कुर्मः। त्रिणे इति सप्तम्यन्तं पदं भवति। च इति अव्ययपदं भवति। जातौ इति जाति इति शब्दस्य सप्तमीविभक्तेः एकवचनं भवति। जातौ इति तत्र सूत्रार्थः न कृतः सामान्यत्वात् इति।
अत्र अनुवृत्तिं पश्यामः यदि तदेव पूर्ववत् तृणे च जातौ न पूर्ववत् कस्यापि अनुवृत्तिः अस्ति वा कोः तत्तत्पुरुषे इत्यस्मात् कोः इति अनुवर्तते। अपि च आम् कत् कत् अपि एतेन विधीयते खलु, अतः कत् कत् इत्यस्यापि अनुवर्तनं वर्तते, तत्पुरुषे इत्यस्यापि अनुवर्तनं वर्तते। उत्तरपदे इति तत्र अधिकारः सम्बध्यते। अस्तु, आम् तर्हि किमुच्यते, तृणशब्दे कोः कत् स्यात् जातौ वाच्यायाम् इति व्याख्याता कथयति सूत्रार्थम्। एवं खलु, जातिश्च अस्माकं परिचिता, वयं बहुवारं जातिविषयं पठितवन्तः स्मः। जातेर्स्त्रीविषयादयो पदादित्यत्र वा, जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम् इत्यत्र वा, अतः जातिः अस्माकं बुद्धौ वर्तते। अस्तु, तर्हि किं कथयति, तृणशब्दे कोः कत् स्यात् जातौ वाच्यायाम् इति। उदाहरणं किं, कत् तृणम् इति। समीचीनं। तर्हि कथं तत्र विग्रहः कथम् इति चेत्, तद् कुत्सितं तृणं, कत् तृणं, कूतृणसु इति अलौकिकविग्रहः। कूतृण इति अवस्थायां कुवदिप्रादयः इति समासः, प्रातिपदिकसंज्ञा सुब्लुक् कुतृण इत्यवस्थायां, तृणे च जातौ इत्यनेन जातौ गम्यमानायां तत्र कूस्थाने कदादेशः, अतः कत् तृण कत् तृण इति तत्र प्रयोगः सिद्धः भवति। कथयति अग्रे व्याख्याता, तृणजातिविशेषोऽयम् इति। कत्तृणं नाम तृणाः भवन्ति खलु, तेषां जातिविशेषः कश्चन वर्तते, कत्तृणम् इति। तत्र कोशप्रामाण्यमपि ददाति। अस्त्रीकुशङ्कुथो दर्भः पवित्रमथ कत्तृणम् इत्यमरः इति कथयति। ततः एतावान् एव विशेषः अस्मिन् सूत्रे वर्तते। समीचीनम् इति कदादेशप्रपञ्चम् एतावता प्रपञ्चितम्। इदानीं कादेशप्रपञ्चनम् अग्रे क्रियते, तदर्थं सूत्रम् आरभ्यते। सूत्रं वर्तते कापथ्यक्षयोः इति। समीचीनं। सूत्रार्थः मूले नोक्तः, परन्तु व्याख्यात्रा उच्यमानः वर्तते। परन्तु ततः परमपि वयं पदपरिचयम् एकवारं पश्यामः। का इति लुप्तप्रथमान्तनिर्देशः भवति। नाम तत्र प्रथमाविभक्तिः यद्यपि तत्र वर्तते, परन्तु तत्र तस्याः प्रथमाविभक्तेः तत्र लुक् भवति। अस्तु, आकारान्तता अस्य शब्दस्य अस्ति एव, नाम अस्य आदेशभूतस्य शब्दस्य। द्वितीयं पदं भवति कापथ्यक्षयोः इति। तत्र सप्तमी विभक्तिः अस्ति, द्विवचनं च वर्तते। इतरेतरयोगद्वन्द्वः भवति। पन्थाश्च अक्षश्च पथ्यक्षौ तयोः पथ्यक्षयोः इति। कोः तत्तत्पुरुषेचि इत्यस्मात् सूत्रात् कोः इति अनुवर्तते। उत्तरपदे इत्यस्य च अधिकारः अत्र वर्तते एव। अस्तु, ततः इदानीं सूत्रार्थं पश्यामः। व्याख्यात्रा सूत्रार्थः उच्यमानः अस्ति। किमुच्यमानं वर्तते, पथिन् अक्ष अनयोः परतः, नाम एतौ यदा परतः भवतः क्रमशः नाम तत्तद् उदाहरणे परतः तु कश्चन एकः एव एकस्मिन् समये भवति इत्यर्थः। अस्तु, पथिन् अक्ष अनयोः परतः कोः का इत्यादेशः स्यादित्यर्थः। नाम कु इत्यस्य स्थाने का इति आदेशः भवति इति। ततः उदाह्रियते किं, कापथम् इत्युदाह्रियते। तत्र कथं विग्रहः इति चेत्, कुत्सितः पन्थाः खलु, कुत्सितः पन्थाः इति विग्रहः क्रियते। ततः कु पथिन् सु इत्यवस्थायां कुगतिप्रादयः इत्यनेन सूत्रेण तत्र
समासः भवति प्रातिपदिकसंज्ञा सुबुलुक् कु पथिन् इति लभ्यते। ततः कु स्थाने का आदेशः कापथ्यक्षयोः इत्यनेन सूत्रेण क्रियते। अतः का पथिन् इति लभ्यते। का पथिन् इत्यवस्थायां ऋक्पूरब्धूः पथामानक्षे इत्यनेन अस्माभिः पूर्वं पठितेन सूत्रेण सर्वसमासान्तप्रकरणे पठितेन सूत्रेण तत्र समासान्तः अ इति प्रत्ययः क्रियते। अतः का पथिन् इत्यवस्थायां नस्तद्धिते इत्यनेन सूत्रेण का पथिन् इत्यत्र यः टिभागः वर्तते तस्य लोपः भवति। अतः कापथ इत्यवस्थायां तत्र कापथ इत्यवस्थायां तद् व्याख्याता अपि एतत् सर्वं कथयन् अस्ति। पश्यन्तु, कुगतिप्रादयः इति समासः ऋक्पूरब्धोः इति अप्रत्ययः। ततः मूले पाठः वर्तते कापथम् इति। ततः अग्रे पूर्वं पठितां व्यवस्थां स्मारयति। पदः सङ्ख्याव्ययादेः इति अस्माभिः पूर्वं पठितं वर्तते। तेन नाम सङ्ख्यापूर्वकत्वं यदा पथिन् शब्दस्य भवति अथवा अव्ययपूर्वकत्वं यदा पथिन् शब्दस्य भवति तदा तत्र नपुंसकत्वं भवति इति नियमः अस्माभिः पूर्वं पठितः वर्तते। अतः नपुंसकत्वे सति अत्र सुप्रत्ययः आयाति, तस्य स्थाने अम् इति भवति। ततः पूर्वरूपे सति कापथम् इति रूपं सिद्ध्यति। तत्र मूले कापथम् इति उदाहरणं दत्तं वर्तते। समीचीनं। अग्रे कथयति व्याख्याता। कापथ इति पाठे, कापथः इति पाठे शाकल्यलोपः वर्तते। तत्र कापथः इति पाठे तु बहुव्रीहिः इति, नाम तदा तत्र बहुव्रीहिः आश्रयणीयः। यतः पथः सङ्ख्याव्ययादेः इति बहुव्रीहेः विषयः न। अतः तत्र तु बहुव्रीहिं समाश्रित्य कुत्सितः पन्थाः यस्य राज्यस्य अथवा यस्य तत्र नगरविशेषस्य अथवा अन्यपदार्थः तर्हि पुंलिङ्गे एव आश्रयणीयः। यदि अत्र नाम अस्माभिः बहुव्रीहिः आश्रयणीयः तर्हि तादृशस्य कस्यचित् पुंलिङ्गे विद्यमानस्य कुत्सितः पन्थाः यस्य इति विग्रहे सति कापथः इति प्रयोगः सिद्ध्यति इति। देशः इति सत्यं मम अधुना स्मरणे आगतं। देशः इति अध्याहर्तुं शक्यते उत्तरपदार्थत्वेन। कुत्सितः पन्थाः यस्मिन् देशे अथवा यस्य देशस्य सः देशः कापथः देशः इति तत्र एवं रीत्या बहुव्रीहौ तथापि समन्वयनं कर्तुं शक्यते। यदि कापथः इति पाठः क्वचित् दृश्यमानः वर्तते कौमुद्यां मूले इति। यद्यपि अत्र तु अस्माकं पुरतः कापथम् इत्येव तत्र पाठः वर्तते। अस्तु, भवतु। ततः परं किं कथयति? काक्षशब्दे समासं दर्शयति। नाम अपरम् उदाहरणम् अस्माभिः काक्षः इति खलु साधनीयम्। अतः तत्र समासं दर्शयति। किं दर्शयति? अक्षशब्देन तत्पुरुषः इति मूले उक्तं खलु, अक्षशब्देन तत्पुरुषः। तर्हि कथं तत्र विग्रहः इति चेत् कुत्सितम् अक्षं नाम इन्द्रियम्। अक्षं नाम इन्द्रियम् इत्यपि एकः अर्थः। अक्षः इति अस्माभिः तद् क्रीडाविशेषायै प्रयुज्यमानः साधनविशेषः अक्षैर्दीव्यति इत्यादि उदाहरणेषु अस्माभिः कारकप्रकरणे यत् पठितं सोऽपि एकः अर्थः वर्तते। अक्षमिति इन्द्रियार्थमपि अत्र प्रयुज्यमानं वर्तते। नेत्रेन्द्रियमेव वा अथवा सर्वसामान्येन्द्रियाय अक्ष इति शब्दः अकारान्तः अपि अस्ति वा, तदर्थं तु तत्र कोशः अपि द्रष्टव्यः। अस्तु, तर्हि किं कथयति? अक्षं कुत्सितम् अक्षम् अर्थात् इन्द्रियम् इति विग्रहे कुगतिप्रादयः इत्यनेन समासः। अलौकिकविग्रहः कथं? कु अक्ष सु, तस्य स्थाने अम्। अतः कुगतिप्रादयः इत्यनेन तत्र समासः भवति। प्रातिपदिकसंज्ञा सुलुक् तत्र कु अक्ष इत्यवस्थायां तत्र प्रकृतसूत्रेण कापथ्यक्षयोः इत्यनेन सूत्रेण अक्षशब्दे परतः कुस्थाने कादेशः का क्ष का अक्ष इत्यवस्थायां सवर्णदीर्घे सति तत्र काक्षः इति प्रयोगः सिद्ध्यति इत्यर्थः।
समीचीनम्। अग्रे कथयति अक्षिशब्देनेति मूले अक्षिशब्देन बहुव्रीहिर्वा इति नाम अक्षिशब्देन समासः यदि कर्तव्यः तदापि अक्षशब्दः परतः लभ्यते। कथं लभ्यते इति चेत् तत्रापि नाम अक्षिशब्दमादाय अपि अत्र समासः वक्तुं शक्यते। कथं तत्र विग्रहः कश्च समासः आश्रयणीयः इति चेत् कथयति। किं कथयति पश्यन्तु। कुत्सिते अक्षिणी यस्य इति विग्रहे इति विग्रहः कथं तर्हि अलौकिकविग्रहः कथं तत्र कु अक्षि औ द्विवचने किल ततः बहुरीः समासः अनेकवन्यपदार्थे प्रातिपदिकसंज्ञा सुब्लुक् कु अक्षि इति आयातं ततः बहुव्रीहौ सख्यक्षणोः स्वाङ्गात् षच् इति षच् समासान्तः प्रत्ययः अक्षि इति स्वाङ्गवाचकत्वं भजते एव। अतः तत्र षचि सति कु अक्षि अ षचः कः अवशिष्यते अ अवशिष्यते। अतः कु अक्षि अ इत्यवस्थायाम् अक्षि इत्यत्र यः इकारः वर्तते तस्य इवर्णस्य लोपः। अतः कु अक्ष अ कु अक्ष अधुना अक्षशब्दः परतः लब्धः। अक्षशब्दः परतः लब्धः यदि तर्हि कापथ्यक्षयोः इत्यनेन सूत्रेण कु स्थाने कादेशः का अक्ष मेलनेन सवर्णदीर्घे सति काक्ष सुसस्य रुत्वविसर्गे सति काक्षः इति प्रयोगः भवति सिद्धः इत्यर्थः। समीचीनम्। एवञ्च अत्र एवं प्रकारान्तरेण अपि अत्र काक्षः इति रूपस्य सिद्धिः भवितुम् अर्हति इति कश्चन विशेषः अत्र उक्तः। समीचीनं भवतु। ततः परम् अत्र अस्मिन् सूत्रे तु एतावानेव विशेषः। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अष्टाध्याय्यां क्रमेणैव इमानि सूत्राणि अत्र उच्यमानानि सन्ति। अतः अत्र साक्षात् अग्रिममेव सूत्रम् अष्टाध्याय्याः अग्रे वक्ष्यमाणं वर्तते उच्यमानं वर्तते। सूत्रं भवति ईषदर्थे इति। ईषदर्थे इत्यत्र एकमेव पदं वर्तते। तच्च पदं सप्तमी विभक्तेः एकवचने वर्तते। तत्र ईषदर्थः तस्मिन् ईषदर्थे षष्ठी तत्पुरुषसमासः आश्रीयते। यद्यपि तत्र ईषद् इति नाम अव्ययं भवति तथापि तस्य अव्ययरूपस्य निर्देशार्थम् अनुकरणं कृत्वा विग्रहं वक्तुम् ईषदः अर्थः एवं रीत्या षष्ठ्यां प्रयोक्तुं शक्यते। अथवा ईषच्चासौ अर्थश्च एवं रीत्या तत्र कर्मधारये अपि ईषदर्थः इति वक्तुं शक्यते। ततः तस्य सम्पन्नस्य समस्तपदस्य ईषदर्थ इत्यस्य सप्तमी विभक्तेः एकवचने तत्र ईषदर्थे इति प्रयोगः भवति। सम्पन्नस्य शब्दस्य इति वक्तव्यम्। ईषदर्थ इति सम्पन्नस्य समस्तशब्दस्य सप्तमी विभक्तेः एकवचने ईषदर्थे इति प्रयोगः भवति। समीचीनं। तर्हि इदानीं सूत्रार्थः कर्तव्यः इति चेत् कस्य कस्य अनुवर्तनम् इति चेत् तत्र कापथ्यक्षयोः इत्यस्मात् सूत्रात् का इत्यनुवर्तते। कोः तत्पुरुषेचि इत्यस्मात् सूत्रात् कोः इत्यनुवर्तते। उत्तरपदे इत्यस्य अधिकारस्तु वर्तते एव। समीचीनं। मूले तु अविशेषत्वात् सूत्रार्थः नोक्तः। अतः सः सूत्रार्थः अस्माभिः पूर्तिर्ज्ञेयः। तत्र कथमुच्यते सूत्रार्थः इति चेत् ईषदर्थे विद्यमानस्य कोः का इत्यादेशः स्यात् इत्यर्थः। नाम
ईषदर्थे अपि उपयुज्यते कः कु इति। अतः ईषदर्थे उपयुज्यते यः कु इति तस्य स्थाने का इति आदेशः भवति। कुत्सितार्थे अपि उपयुज्यते कु इति, परन्तु ईषदर्थे अपि उपयुज्यते। समीचीनम्। आम्, तर्हि कथम् उदाहरणं, किम् उदाहरणं दत्तं? मूले उच्यते ईषज्जलं काजलम् इति। तर्हि तत्र ईषज्जलम् इति लौकिकविग्रहः भवति। कूजलसु इति अलौकिकविग्रहः भवति। कुगतिप्रादयः इत्यनेन समासः प्रातिपदिकसंज्ञा सुबलुक् कूजल इत्यवस्थायाम् ईषदर्थे इत्यनेन सूत्रेण कु इत्यस्य स्थाने का इति आदेशः क्रियते। अतः काजल काजल इत्यस्मात् शब्दात् सुप्रत्ययः तस्य स्थाने अं पूर्वरूपादिकं कृत्वा काजलम् इति रूपं सिद्ध्यति इत्यर्थः। समीचीनं। नाम ईषज्जलं तावदेव। ततः अग्रे व्याख्यातरा किमुक्तम्? ईषज्जलम् इति विग्रहे कुगति इति समासः, कुगतिप्रादयः इति समासः तथैव अस्माभिः कृतम्। अग्रे उच्यते नित्यसमासत्वात् अस्वपदविग्रहप्रदर्शनम् इति। अतः ईषज्जलम् इति अस्वपदविग्रहः खलु एषः। कुतः? नित्यसमासः एषः। कूजलम् इति लौकिकविग्रहः दर्शयितुं न शक्यते। कूजलमिति पार्थक्येन न दर्शयितुं शक्यते। साक्षात् यथा अव्ययीभावादिषु अस्माभिः ज्ञातं। तर्हि अत्र ईषदर्थे विद्यमानं वर्तते कु इति, तत्तु समस्तपदे उपयुज्यते, परन्तु लौकिकविग्रहवाक्ये तत्र ईषद् इति शब्दमादाय अस्वपदविग्रहः अत्र प्रदर्श्यते इति। अतः एतादृश अस्वपदविग्रहप्रदर्शनेन तत्र अस्य समासस्य नित्यसमासता गम्यते इत्यर्थः। समीचीनम्। अग्रे किं कथयति? व्याख्याता किं कथयति? कुत्सितः आम्लः काम्लः इत्यत्र कोः कत्तत्पुरुषे ची इति कदादेशमाशङ्क्याः अजादावपि इति। मूले किमपि उक्तं पश्यन्तु। अजादावपि परत्वात् कादेशः काम्लः इत्युच्यते। वस्तुतः तत्र कुत्सितः आम्लः काम्लः इति यदि अर्थः क्रियेत, अङ्गीकुर्मः। कोः कत्तत्पुरुषे चेति पूर्वसूत्रम्, अपि च ईषदर्थेति परसूत्रम्। परन्तु कुत्सितः आम्लः काम्लः इत्यवस्थायां, नाम एतादृशे अर्थे कुत्सितः आम्लः कोः तत्तत्पुरुषे ची इति यः कदादेशः अत्र प्राप्यमाणः वर्तते, तस्य कदादेशस्य ईषदर्थे इत्यनेन बाधः भवति। तदेव खलु उक्तम् अजादित्वात् परत्वात् कादेशः इति खलु उक्तं मूले। नाम अजादित्वात् परत्वात् कादेशः, अजादित्वं कस्मिन् उदाहरणे? काम्लः इत्यत्र अस्मिन् उदाहरणे। कुतः? तत्र विग्रहः कथमेतेन प्रदर्श्यते चेत् कुत्सितः आम्लः काम्लः इत्युच्यते। आम्लः नाम तद् रसविशेषगुणवान्, रसगुण तत् अम्लेषु एकं भवति खलु, अम्लस्य भावः आम्लः इति। अतः कुत्सितः एषः आम्लः इति विग्रहे सति तत्र कोः तत्पुरुषे ची इत्यस्य तु तत्र ईषदर्थे इत्यनेन बाधः कर्तुं शक्यते वा इति चिन्तनीयमस्ति। परन्तु कोः कत्तत्पुरुषे ची इत्यनेन कु इत्यस्य अर्थः तु न निर्दिष्टः खलु, वा न वा? अस्तु, तर्हि यदि तेन अर्थः न निर्दिष्टः, यदि नाम कु नाम कोः कत्तत्पुरुषे ची, अत्र किञ्चित् अवधानं कुर्वन्तु। कोः तत्पुरुषे ची इत्यनेन यदि अर्थः न दृष्टः, तर्हि तत्रापि वयं कु इत्येतं शब्दं
कुत्सितार्थे अपि स्वीकर्तुं शक्नुमः, अपि च ईषदर्थे अपि स्वीकर्तुं शक्नुमः वा न वा? परन्तु उदाहरणेषु तत्र कुत्सितार्थः एव प्राधान्येन दर्शितः, कुत्सितः अश्वः इति। तत्र कु इत्यस्य एव केवला चर्चा कृता वर्तते। तत्र कु इति कुत्सितार्थे ग्राह्यः इति चेत् तर्हि इति तु नास्ति, नाम ईषदर्थे अपि स्वीकर्तुं शक्यते इति भाति। परन्तु व्याख्यात्रा या पङ्क्तिः अधुना उच्यमाना वर्तते तस्यां पङ्क्तौ किञ्चित् अव्यवस्था दृश्यते, पश्यन्तु इति मम भाति, भवन्तः अपि शृण्वन्तु। किमुच्यते? कुत्सितः आम्लः काम्लः इत्यत्र कोः कत्तत्पुरुषेचिति कदादेशम् आशङ्क्य आह। यदि कोः तत्पुरुषेचि इत्यनेन, इदानीं शृण्वन्तु अवधानेन किं वदामि, कोः पुरुषेचि इत्यनेन कुत्सितः आम्लः नाम कुत्सितार्थे कुशब्दः उपयुज्यमानः वर्तते, तर्हि तु ईषदर्थे इत्यनेन तस्य बाधः एव न स्यात्। ईषदर्थे इत्यनेन कादेशविधायकेन सूत्रेण तस्य बाधः एव न स्यात्। कुतः? सम्बन्धः एव नास्ति। कुतः? तेन तु कुत्सितार्थे उच्यते कुत्सितः आम्लः, एतेन तु ईषदर्थे उच्यते, नाम ईषदर्थे विद्यमानस्य कुस्थाने कादेशः भवति। अतः कथं परत्वात् ईषदर्थे इति एतस्य बाधं कुर्यात्? न खलु स्यात्। अतः अत्र यः विग्रहः व्याख्यात्रोक्तः तस्मिन् विग्रहे किञ्चित् कर्तव्यः परिष्कारः। तत्र कुत्सितः आम्लः इति उक्तवान् खलु सः, तत्र वक्तव्यं ईषद् आम्लः काम्लः एवं वक्तव्यं वस्तुतः तत्र, वा न वा? ईषद् अम्लः, अम्लः अपि न अम्लः इत्यपि स्वीकर्तुं शक्यते, आम्लः इत्येव स्वीकर्तव्यः इति नास्ति, अम्लशब्दः अपि स्वीकर्तुं शक्यते। अतः ईषद् अम्लः आम्लः, आम् ईषद् अम्लः नाम तत्र ईषदर्थे कु यः प्रयुक्तः तत्र अजादिपदे परतः अम्ल इति अजादिः वर्तते, अथवा आम्ल इति वा अजादिः वर्तते खलु। कोः कत्तत्पुरुषेचि इत्यनेन कदादेशः प्राप्तः, यतः तत्र तु अर्थनिर्देशः न कृतः वर्तते, अतः कदादेशः प्राप्तः, अतः कदादेशे प्राप्ते सति परत्वात् एतेन तस्य बाधः कृतः। केन? ईषदर्थे इत्यनेन, नाम ईषदर्थे यदि कुप्रयुक्तः तदा तत्र कदादेशो न भवति, अपि तु तत्र कादेशः एव भवति इति। यतः यदि ईषदर्थे इत्यनेन बाधः कर्तव्यः तर्हि येन सूत्रेण अत्र प्राप्तिः जायमाना वर्तते सः तदपि अत्र ईषदर्थे एव प्रापयेत्। कदादेशम् ईषदर्थे एव प्रापयेत्। तत् किं? कोः तत्पुरुषेचि इति। ईषदर्थे तु कादेशं तत् प्रापयितुं शक्नोति इत्येव। कुतः? यतः तत्र अर्थनिर्देशः न कृतः, नाम कु कस्मिन् अर्थे ग्राह्यः, कुत्सितार्थे ग्राह्यो वा ईषदर्थे ग्राह्यो वा इति निर्देशः न कृतः वर्तते। अतः कु अम्लः इत्यवस्थायां तस्य प्राप्तिः भवितुम् अर्हति, परन्तु प्राप्तौ सत्यामपि अत्र कदादेशः नापेक्षितः, ईषदर्थे तु कादेशः एव अपेक्षितः। अतः परत्वात् नाम ईषदर्थे इत्यनेन सूत्रेण परत्वात् कोः कत्तत्पुरुषेचि इति सूत्रस्य बाधः क्रियते इति तत्र अस्माभिः भवति अवगन्तव्यम्। एवञ्च अत्र मम एवं भाति, यदि भवतामपि अत्र युक्तिः काचित् दृश्यते तर्हि तां युक्तिं पुरस्कृत्य भवन्तः अपि अत्र विचारं शक्नुवन्ति कर्तुं। समीचीनम्। अतः सा एषा नाम अत्र विग्रहे अपि ईषद् आम्लः काम्लः एवं रीत्या पङ्क्तेः आरम्भः कर्तव्यः। ईषद् आम्लः काम्लः इत्यत्र कोः तत्पुरुषेचिति कदादेशम् आशङ्क्य आह, नाम तदेव अस्यापि बुद्धौ एतेनपि कोः तत्तत्पुरुषेचि इत्यस्य सूत्रस्य उदाहरणानि कुत्सितः अश्वः कदश्वः एवमेव किमासीत् कुत्सितः अश्वः कदश्वः कुत्सितम् अन्नं कदन्नम् इत्येवमेव तत्र मूले एव विग्रहः तथा दृष्टः। यद्यपि तत्र ईषदन्नं कदन्नम् इत्यपि भवितुम् अर्हति इति तत्र मम तथा भाति। यतः कु तत्र कुत्सितार्थे एव ग्राह्य इति तत्र निर्देशः नास्ति। समीचीनम्। आम्, ईषदर्थे तत्र कुस्थाने कादेशः भवति इति खलु उच्यते।
कु इत्यस्य स्थाने कादेशः भवति इति ईषदर्थे इति अग्रे आरब्धं खलु। तर्हि तत्र एकः विषयः इतोपि मम बुद्धौ यः सद्यः स्फुर्यमाणः वर्तते तं विचारं भवतां पुरतः उपस्थापयामि। ईषदर्थे कु स्थाने का इति आदेशः भवति इति आरभ्यते इदं सूत्रम्। तत्र च उत्तरपदस्य निर्बन्धः न कृतः खलु। उत्तरपदं तु यत्किमपि स्यात् वा न वा। तर्हि ईषदर्थे कूस्थाने कादेशः एतेन उच्यमानः वर्तते। तर्हि तत्र विशेषविधानसामर्थ्यात् नाम प्राक्तनेन केनचन सूत्रेण अत्र ईषदर्थे अपि कत् इति आदेशः प्राप्यमाणः अस्ति एव खलु। अतः एव एतत् सूत्रमारब्धं किम् ईषदर्थे। समीचीनम्। तर्हि ईषदर्थे इति यः अत्र आरम्भः कृतः अस्ति खलु तस्य आरम्भसामर्थ्यात् कोः कत्तत्पुरुषेचि इत्यनेन सूत्रेण तु तर्हि केवलः तत्र कुत्सितार्थः एव गृह्येत अथवा अर्थद्वयमपि ग्राह्यम् इत्येव तत्र समन्वयनं कर्तव्यम्। ईषदर्थोऽपि ग्राह्यः कुत्सितार्थोऽपि ग्राह्यः। तत्र ईषदर्थे न कदादेशः अपि तु कादेशः इत्येव तत्र वक्तव्यम् न वा इति समन्वयनं कर्तव्यम्। आमां तत्र पश्यन्तु तत्पुरुषे कृते बहुलम् इत्यस्य कृते अजादिपरकत्वं खलु अपेक्षितं। यत्र तु अजादिपरकत्वं नास्ति तत्र तु ईषदर्थे इति सूत्रमपेक्षितमेव काजलम् इत्यादिषु। समीचीनं। परन्तु अजादावपि तत्र यदि कोः तत्तत्पुरुषेचि इत्यनेन कदादेशः प्राप्तः तर्हि तस्यापि बाधः भवतु इति चेत् परत्वात् ईषदर्थे इत्यनेन बाधः भवति। अतः काम्लः इत्यादीनि एव रूपाणि भवन्ति, कदम्लः इत्यादीनि रूपाणि न भवन्ति इत्यर्थः। परन्तु कुत्सितः आम्लः व्याख्यात्रा यः विग्रहः प्रदर्शितः कुत्सितः आम्लः काम्लः इति सः विग्रहः तु न युज्येत इति भाति। कुतः अन्यथा तत्र ईषदर्थे इत्यनेन सूत्रेण तस्य बाधः एव न स्यात्। कुतः अर्थभेदः अस्ति खलु। ईषदर्थे सत्येव एषः बाधं कर्तुं शक्नुयात्। अतः ईषद् अम्लः एवं रीत्या एव तत्र विग्रहः कर्तव्यः। ईषदम्लः इत्यस्याम् अवस्थायाम् अत्र नाम ईषदर्थे इत्यनेन कादेशः एव भवति परत्वात्, न तु कदादेशः भवति। कदादेशस्य परत्वात् ईषदर्थे इत्यनेन सूत्रेण बाधः भवति इति कृत्वा। समीचीनम्। अतः अयं विचारः अत्र किञ्चित् जागरूकतया चिन्तनीयः। कुत्सितः आम्लः इति यः विग्रहः दर्शितः तस्य स्थाने ईषद् आम्लः इति व्यवहर्तव्यमिति मम मतिः। अग्रे भवन्तः अपि सुधीयः श्रोतारः निर्णयं करिष्यन्त्येव। अस्य पङ्क्तेः अस्याः सङ्गतिः यदि भासेत तर्हि निश्चयेन मामपि सूचयन्ति। अन्यथा तत्र चिन्ता नास्ति, सङ्गतमेव अस्माभिः ग्राह्यं भवतु इति एतावान् विशेषः एतत् सूत्रगतः। किं सूत्रगतः? ईषदर्थे इति। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं प्रविशन्तः स्मः। अग्रिमं सूत्रं वर्तते विभाषापुरुषे इति। विभाषापुरुषे इत्यत्र तत्र पदद्वयं भवति। विभाषा इति एकं पदं वर्तते, प्रथमाविभक्तेः एकवचनान्तं तद्भवति। पुरुषे इति सप्तम्यन्तं भवति।
सप्तमीविभक्तेः एकवचनान्तं भवति। प्रकृते तदेव कापथ्यक्षयोः इत्यस्मात् सूत्रात् का इति अनुवर्तते, कोः तत्तत्पुरुषेच इत्यस्मात् कोः इति अनुवर्तते, अलुगुत्रपदे इत्यस्मात् उत्तरपदे इत्यस्य अधिकारस्तु वर्तते एव। मूले सूत्रार्थः कृतः वा न कृतः, व्याख्याता किमपि कथयन्नस्ति वा कथयति। किं कथयति? कोः का इति आदेशः इति शेषः, नाम शेषपूरणेन एव व्याख्यात्रा अपि तत्र सूत्रार्थः उक्तः। तर्हि पूर्णतया सूत्रार्थः अस्माभिः कर्तव्यः कः? नाम पुरुषशब्दः यदा परतः भवति तदा कु इत्यस्य स्थाने का इति आदेशः विकल्पेन भवति इत्यर्थः। समीचीनम्। अतः कुगतिप्रादयः इति सूत्रपठनसमये अस्माभिः कुपुरुषः इति यदुदाहृतं तत्र कापुरुषः इत्यपि उदाहरणान्तरम् अवगन्तव्यं। समीचीनं। सा व्यवस्था तत्र नोक्ता, नाम तत्र कुगतिप्रादयः इत्यस्य सूत्रस्य अवगमनाय तत्र सद्यः अनपेक्षितत्वान् नोक्ता, परन्तु अत्र तु अस्माभिः द्रष्टव्या सा व्यवस्था। समीचीनम्। आम्, तर्हि कुत्सितः पुरुषः इति लौकिकविग्रहः, कुपुरुषसु इति अलौकिकविग्रहः, ततः कुगतिप्रादयः इति सूत्रेण समासः, प्रातिपदिकसंज्ञा सुब्लुकु कुपुरुष इति लभ्यते। ततः विभाषापुरुषे इत्यनेन सूत्रेण कु इत्यस्य स्थाने विकल्पेन कादेशः भवति। अतः कादेशपक्षे का पुरुष सुसस्य ऋत्विसर्गे सति का पुरुषः इति रूपं सिद्ध्यति। एवमेव तत्र यत्र कादेशः न भवति तत्र तु कुपुरुषः इति भवत्येव इति वयं जानीमः। समीचीनं भवतु। अग्रे किमुच्यते? अप्राप्तविभाषेति, अर्थात् मूले द्रष्टव्यं किमुक्तं, कः विचारः? अप्राप्तविभाषेयम् इति, नाम पुरुषशब्दे परतः तत्र येन केनापि एतावता कादेशः कु इत्यस्य न विहितः, विकल्पेन न विहितः। अतः कादेशस्य अप्राप्तौ सत्याम् आरब्धा एषा विभाषा अप्राप्तविभाषा भवति इत्यर्थः। प्राप्तविभाषा, अप्राप्तविभाषा, उभयत्र विभाषा, व्यवस्थितविभाषा इति च विभाषा प्रपञ्चम् वयं तत्र विस्तरेण तत्र नवेति विभाषा इति सूत्रपठनवेलायां प्रपञ्चितवन्तः, अतः तद्भवन्तः जानन्ति। अस्तु, अग्रे उच्यते ननु कोः ईषदर्थकत्वे सति, नाम कु इत्यस्य यदा ईषदर्थः स्वीक्रियते तदा ईषदर्थे इति नित्ये कादेशे प्राप्ते विकल्पसम्भवः इत्यत आह ईषदर्थे हीति। कथमुच्यते? ननु कोः ईषदर्थकत्वे, नाम ईषदर्थकत्वं यदा तस्य स्वीकरिष्यते वा न वा, ईषदर्थे इति नित्ये कादेशे प्राप्ते विकल्पसम्भवः इत्यत आह ईषदर्थे हि इति उपरि उच्यते। किमुच्यते? ईषदर्थे हि पूर्वविप्रतिषेधः नित्यमेव इति। ईषत्पुरुषः पूर्णतया पुरुषः न, ईषत्पुरुषः नाम कानिचन एव लक्षणानि तस्मिन् पुरुषस्य दृश्यन्ते, अन्यानि लक्षणानि तु भिन्नानि एव सन्ति इति एतादृश अर्थे तत्र नित्यतया एव, नाम पूर्वविप्रतिषेधेन, पूर्वविप्रतिषेधः नाम तत्र अस्माभिः पूर्वमेते एषः विचारः कृतः अस्ति, तथापि स्मारयामि। विप्रतिषेधे परं कार्यं, नाम तुल्यबलविरोधे परं कार्यं भवति इति, परन्तु तत्र परशब्दः तत्र इष्टवाचकः वर्तते। यदा प्रयोगस्य सिद्धिः पूर्वेण अपेक्षिता भवति अथवा पूर्वेण जायमाना भवति तदा विप्रतिषेधे पूर्वं कार्यम् इत्यपि भवति इति अस्माभिः पूर्वम् असकृतस्थलेषु तत्र श्रुतं वर्तते। असकृतसूत्रपठन नाम विभिन्नेषु विचारेषु अयं विचारः श्रुतः वर्तते। अतः तत्र
किञ्च विप्रतिषेधे परं कार्यम् इत्यत्रापि अयं विचारः क्रियते। आं, तर्हि परशब्दः इष्टवाचकः इति कृत्वा अत्र पूर्वविप्रतिषेधः आश्रीयते। तर्हि पूर्वविप्रतिषेधे सति तत्र ईषदर्थे विभाषा पुरुषे इत्यनयोः तत्र नाम तुल्यबलविरोधे सति पूर्वस्य एव प्रवृत्तौ सत्यां तत्र नित्यतया एव किं भवति, कादेशः भवति। परन्तु कदा, यदा कु इति ईषदर्थे अस्माभिः स्वीक्रियमाणं भवति। अतः का पुरुषः इत्येव तत्र उदाहरणं। कुत्सितार्थे तु विकल्पः, का पुरुषः कुपुरुषः इति। समीचीनम्। अग्रे उच्यते वृत्त्यनुसारेण इदमुक्तं, नाम वृत्तिना काशिकावृत्तिग्रन्थे इदं तत्र उच्यते। पूर्वविप्रतिषेधस्य भाष्य अनुक्तत्वात्, नाम भाष्ये इदं नोक्तम्, अतः वृत्तिकारमतानुसारम् इदं ज्ञातव्यम् इत्यर्थः। समीचीनम्। आं, तर्हि पूर्वविप्रतिषेधः भाष्ये नोक्तः यदि, तर्हि अपि दीक्षितेन तु अत्र आदरपूर्वकं स्वीकृतं। यदि दीक्षितस्यापि अत्र असम्मतिदृष्टिः अभविष्यत् तर्हि निश्चयेन कथयति स्म इति तु वृत्तिकारः अथवा तत्र नाम वृत्तिकारेण एव इदमुक्तं, भाष्ये नास्ति, अतः किमपि यथा पूर्वं वदति एव खलु प्रामादिकं भाष्यविरुद्धं निर्मूलम् इत्यादि, परन्तु तथा नोक्तवान्। आम्, अस्य ग्रन्थस्य व्याख्याभूतग्रन्थे प्रौढमनोरमायां क्वचिदुक्तं वा न वा इति तु अहं न जानामि। अतः विशेषेण अत्र भाष्य अनुक्तत्वात् तत्र वृत्तिकारस्य एव वचनमिति यद् कथयन्नस्ति तत्र किञ्चित् एकवारम् अस्माभिः प्रौढमनोरमापि द्रष्टव्या। नाम दीक्षितस्य अत्र रुचिः वा अरुचिः वा किं वा इति ज्ञातुं प्रौढमनोरमापि द्रष्टुं शक्यते, अथवा शेखरादयः ग्रन्थाः अपि द्रष्टुं शक्यन्ते। सद्यः तु अत्र पूर्वविप्रतिषेधः बलेन अस्माभिः मूले यथा उक्तं तावत्तु मनसि स्थापनीयम्, अवगन्तव्यञ्च। समीचीनम्। इति एतावान् विशेषः भवति अस्मिन् सूत्रे। कस्मिन् सूत्रे? विभाषापुरुषे इत्यत्र। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति एवं, कवञ्चोष्णे इति। तस्य पदपरिचयं प्राप्नुमः। कवम् इति तत्र प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनं भवति। च इति अव्ययं वर्तते। उष्णे उष्ण इति शब्दस्य सप्तमी विभक्तेः एकवचने पदं भवति उष्णे इति। विभाषापुरुषे इत्यस्मात् विभाषा इत्यनुवर्तते। कापत्यक्षयोः इत्यस्मात् सूत्रात् का इति अनुवर्तते। कस्य अनुवृत्तिः इति? आं, विभाषा इत्यस्य। कुतः? विभाषापुरुषे इत्यतः। ततः कापथ्यक्षयोः इति अस्मात् सूत्रात् का इति अनुवर्तते। कोः कत्तत्पुरुषेचि इत्यस्मात् सूत्रात् कोः इत्यनुवर्तते। उत्तरपदे इत्यस्य अधिकारस्तु वर्तते एव। आं, सूत्रार्थः कृतः, मूले उक्तं, परन्तु व्याख्यात्रा कश्चन विशेषः उच्यते वा तत् पश्यामः। कवञ्चोष्णे कवङ्काचवेति, कवङ्काचवेति इति। आं, सूत्रार्थः उक्तः खलु, उपरि पश्यन्तु। उष्णशब्दे उत्तरपदे, उत्तरपदत्वेन उष्णशब्दः यदा भवति तदा कवङ्काच वा स्यात् इति। कस्य स्थाने? कु इत्यस्य स्थाने कवादेशः कादेशः च भवति इति विकल्पेन भवति इत्यर्थः। नाम एतद् आदेशद्वयम् एकस्मिन् पक्षे एव भवति इत्यर्थः। कथयति विभाषा इत्यनुवृत्तेः इति भावः। उभयाभावे कदादेशः तथा च रूपत्रयम्। नाम अत्र कु इत्यस्य स्थाने कवादेशः अपि च कादेशः यः उच्यमानः वर्तते सः विकल्पेन भवति। नाम एकस्मिन् पक्षे एव कवादेशः कादेशश्च भवति, अपरस्मिन् पक्षे तु कदादेशः सावकाशः कोः कत्तत्पुरुषे च इत्यनेन। समीचीनम्। अस्तु, उदाहरणं साधयामः। किम् उदाहरणं साधनीयम्? उदाहरणत्रयम् उक्तवान् खलु व्याख्याता। किम्?
तथा च रूपत्रयं तदाह किमाह कोषणं कोषणं कवोषणं न मूले तु कवोषणमादौ दृश्यते कवोषणं कोषणं कदूषणम् इति अस्तु साधयामः युगपत्सिद्धिः भविष्यति सर्वेषां तत्र ईषद् ऊषणम् इत्यपि विग्रहः भवितुम् अर्हति कुत्सितम् ऊष्णम् इत्यपि भवितुम् अर्हति यद्यपि ईषदर्थे एव अत्र तत्र कु इति प्राधान्येन प्रयोगः दृश्यते अतः तत्र किं क्रियते ईषद् ऊषणम् इति विग्रहे सति तत्र कु उष्णसु इति लौकिकविग्रहे च सति कुगतिप्रादयः इत्यनेन सूत्रेण समासः प्रातिपदिकसंज्ञा सुबुलुकु कु उष्ण इति स्थितिः लभ्यते कु उष्ण इत्यवस्थायां कवञ्चोष्ण इत्यनेन सूत्रेण एकस्मिन् पक्षे कु इत्यस्य स्थाने कवादेशः कव उष्ण मेलनेन गुणे सति कवोष्ण इति रूपं सिद्ध्यति सुप्रत्ययः अमादेशं कृत्वा कवोष्णम् इति सिद्ध्यति कः अर्थः ईषदूषणं यत्र कादेशः भवति तत्र कस्य स्थाने कु इत्यस्य स्थाने अन्या प्रक्रिया विग्रहादिकं सर्वं पूर्ववत् अतः कादेशपक्षे तु तत्र कु इत्यस्य का इति आदेशः भवति का स्थितिः जायते का उष्ण इत्यवस्थायां गुणे सति कोष्ण इति लभ्यते अतः कोष्ण इत्यस्य सिद्धिः भवति तदेव कोष्ण सु अम् इत्यादिकं कृत्वा कोष्णम् इति पदं सिद्ध्यति इति एतद्वयम् एकस्मिन् पक्षे नाम विकल्पेन भवति इति यथा विभाषा इत्यपि अनुवर्तते खलु अतः पक्षे कोः कत्तत्पुरुषे इत्यनेन सूत्रेण कदादेशोऽपि सावकाशः अतः कुस्थाने कदादेशः कत् उष्णम् इत्यवस्थायां जलाञ्जषोन्ते इत्यनेन जष्ट्वात् कदूष्ण इति सिद्ध्यति ततः सु अम् पूर्वरूपादिकं कृत्वा कदूष्णम् इत्यपि प्रयोगः सिद्ध्यति अतः ईषदूषणम् इत्यस्मिन् अर्थे कवोषणं कोषणं कदूषणम् इत्यादयः प्रयोगाः अस्माभिः शक्याः व्यवहर्तुम् इति परन्तु अत्रापि कुशब्दः ईषदर्थपरः एव स्वीकर्तव्यः इति नास्ति तत्र कुशब्दः कुत्सितार्थे अपि स्वीकर्तुं शक्यते तर्हि कुत्सितरूपेण यद् उष्णं जातं वर्तते तथा वा किमपि तत्र अर्थसङ्गतिः कर्तव्या परन्तु ते प्रयोगाः विरलाः एव सन्ति ईषदर्थे एव एतेषां शब्दानां प्रयोगः तत्र प्रसिद्धः वर्तते कवोषणं कोषणं कदूषणम् इत्यादि इति एतावान् विशेषः वर्तते कवञ्चोष्णे इति सूत्रे अष्टाध्याय्यां तावत् इतः परं इतः अग्रे तत्र सूत्रं भवति पथि चच्छन्दसि इति सूत्रं भवति परन्तु तत्सूत्रं छन्दो वेदविषयम् इति कृत्वा न छन्दो विषयं तत्सूत्रम् इति कृत्वा तस्य सूत्रस्य अत्र व्याख्यानं न क्रियमाणं वर्तते कदाचित् तत्र वैदिकप्रकरणे अस्य व्याख्यानं स्यात् अतः अस्तु ग्रन्थे यदा तत्सूत्रम् उपस्थितं भविष्यति तदैव वयं द्रक्ष्यामः समीचीनं सद्यः तु वयम् इदानीम् अग्रिमस्य नाम ततः अपि अग्रिमं यत् सूत्रं वर्तते तस्य सूत्रस्य आरम्भं करिष्यामः अग्रिमं सूत्रं तत्र भवति पृषोदरादीनि यथोपदिष्टम् इति वर्तते समीचीनम् आम् इतः प्राक्तनं सूत्रमासीत् खलु पथि चच्छन्दसि तस्य उदाहरणानि भवतां परिचयाय सामान्येन कथयामि कवपथः कापथः कुपथः इत्यादीनि उदाहरणानि सन्ति अस्तु तद् अत्र न पठ्यते प्रकृतमनुसरामः तत्र पृषोदरादीनि यथोपदिष्टम् तत्र पदपरिचयं प्राप्नुमः पृषोदरादीनि इति प्रथमाविभक्तेः बहुवचनान्तं पदं भवति यथोपदिष्टम् इति
तत्र अव्ययपदं भवति. कथम् अव्ययत्वं भवति इति चेत् भवन्तः जानन्ति अपि, विशेषेण अत्र पुनः स्मरिष्यन्ति. अव्ययीभावप्रकरणे यथा शक्तिम् अनतिक्रम्य यथाशक्ति इति निर्मितं किल, पदार्थानतिवृत्ति अर्थे यथार्थः पदार्थानि एकः यथार्थः तत्र पठितः आसीत्, पदार्थानतिवृत्तिः इति तस्मिन् अर्थे अत्र तद् एवम् उपयुज्यते. नाम अत्र अव्ययीभावः वर्तते, वक्ष्यते, व्याख्यात्रापि वक्ष्यते, तद् द्रक्ष्यामः. अस्तु, अत्र व्याख्यात्रा कश्चन विषयः उच्यते, तत्र विमर्शः पश्चात् करिष्यते. आदौ प्रशोदरादीनि यथोपदिष्टम् इत्यत्र सामान्येन विग्रहं पश्यामः. प्रशोदरादीनि इति, प्रशोदर आदिः येषां तानि प्रशोदरादीनि इति तत्र बहुव्रीहिसमासः क्रियते. समीचीनं. प्रथमाविभक्तेः बहुवचनान्तं भवति, तदुक्तमेव, एवं किल. एवञ्च यथोपदिष्टम् इति, उपदिष्टम् अनतिक्रम्य यथोपदिष्टम् इति विग्रहः भवति. अतः अत्र यथा इति पदार्थानतिवृत्त्यर्थे उपयुज्यते, यथा इति अव्ययम्. अतः तेन सह अत्र समासः भवति. यथोपदिष्टं, यथा यथाशक्ति इति साधितम् अस्माभिः, तद् यथोपदिष्ट इति शब्दात् सुप्रत्ययः, तस्य नाव्ययीभावादतोऽन्तु पञ्चम्या इत्यनेन अमादेशः भवति. अतः अत्र यथोपदिष्टम् इति अव्ययपदं, नाम अव्ययीभावनिष्पन्नम्, अव्ययीभावसमासनिष्पन्नम् अव्ययपदमिदं भवति. वक्ष्यते, व्याख्यात्रापि वक्ष्यते. परन्तु सामान्येन तत्र आदौ सूत्रार्थप्रपञ्चे अथवा सूत्रप्रपञ्चे प्रवेशः भवतु, एतदर्थं सामान्येन अत्र उच्यते. अस्तु, सूत्रार्थः द्रष्टव्यः. ततः अपि पूर्वं प्रशोदरादिगणे सामान्येन ये शब्दाः पठ्यन्ते, ते शब्दाः अत्र, तान् शब्दान् एकवारं द्रक्ष्यामः. गणपाठः मम पुरतः अस्ति, भवतां पुरतः अपि स्यात् इति भावयामि. अतः पश्यामः किमुच्यते, के शब्दाः तत्र इति चेत् पृषोदर इति प्रथमः एव शब्दः. ततः पृषोत्थान, बलाहक, जीमूत, श्मशान, उलूखल, पिशाच, वृषी, मयूर इति पृषोदरादिः. ततः तत्र गणान्ते उच्यते, नाम एतद् गणपाठशब्दान्ते उच्यते आकृतिगणः अयं. नाम तत्र एतस्य गणस्य आकृतिगणत्वं भवति इति. तद्विषये अपि चर्चा अग्रे करिष्यते. नाम अत्र एवं जातीयान् अन्यान् अपि शब्दान् अथवा एवं जातीयानि अन्यानि अपि पदानि अत्र अन्तर्भावयितुं शक्नुमः. येषां यथोपदिष्टत्वं भवति. यथोपदिष्टत्वं च किं, तत्तु ज्ञास्यते, अग्रे ज्ञास्यते. व्याख्याता किं कथयन्नस्ति तद्विचारणीयम् अस्ति. पश्यन्तु, आदिशब्दः न प्रभृतिवाचकः, प्रभृतिवाची इति कथयति. प्रशोदरादीनि इत्यत्र अस्माभिः विग्रहः कृतः खलु. प्रशोदरम् आदि, प्रशोदरः आदिः येषां तानि प्रशोदरादीनि इति अस्माभिः तु विग्रहः यः प्रदर्शितः, तत्र तु आदिशब्दः प्रभृतिवाचकः एव स्वीकृतः. प्रभृतिवाचकः नाम आरम्भवाचकः. परन्तु आरम्भवाचकः नास्ति इति अयं कथयति. कुतः? कारणं दर्शयति. तत्र किं, गणपाठे प्रशोदरादिपाठस्य अदर्शनात्. कथमेवं वदति भोः? अग्रे कथयति यथोपदिष्टस्य वैयर्थ्याच्च. एवं किल. एषः यथोपदिष्ट इति पदस्य वैयर्थ्यमादाय आदिशब्दः अत्र प्रभृतिवाचकः नास्ति इति कथयन्नस्ति. अपि च प्रशोदरादिगणे तत्र प्रशोदरादिशब्दः आदिशब्दत्वेन न व्यवहृतः इति कथयति. एवं किल. परन्तु अस्माभिः अधुनैव प्रशोदरादिगणः दृष्टः खलु. तत्र तु प्रशोदरशब्दः दृश्यमानः एव वर्तते. अतः
कथम् एतादृशी पङ्क्तिः अत्र उच्यमाना वर्तते, तत्र जायते काचित् जिज्ञासा। अस्तु, एतां जिज्ञासां बुद्धौ स्थापयन्तु। अग्रिमपाठे वयम् इतोपि विस्तरेण तत्र चर्चां करिष्यामः। तावता अहं भाष्यमपि दृष्ट्वा, शेखरादिकं दृष्ट्वा, एषा पङ्क्तिः युज्यते मानव इति भवद्भिः सह मदीयान् विचारान् भवतां पुरतः उपस्थापयिष्यामि। अद्यतनपाठः अत्रैव अस्माभिः उपसंह्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च समासाश्रयविधिप्रकरणस्य एषः एकविंशः पाठः समाप्तिं सम्पन्नतां गतः।